हरि ओं छात्राः, नमस्ते शारदे देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यां बुद्धिं च देहि मे। कुशलं वा छात्राः? वयम् अद्य तिङन्तपाठस्य द्वितीयभागं पश्यामः। 17 पाठः, गतपाठः सम्यक् अर्थः अभवत् न वा छात्राः? सुप्तिगन्तं पदम् इति पाणिनिमहर्षिः अवदत्। तिङन्तं नाम किं? तिङन्तं नाम क्रियापदं। वाक्यं नाम कर्तृ कर्म क्रियापदानां समूह एव वाक्यं। वाक्यरचना अवसरे क्रियापदम् अनिवार्यं वर्तते। क्रियापदेन विना वाक्यरचनं पूर्णं न भवति। तिङन्तं नाम किं? प्रथमप्रत्ययस्य आदि अक्षरं तथा अन्तिमप्रत्ययस्य अन्तिम अक्षरं तिङ् इति भवति। एते प्रत्ययाः धातुभ्यः विधीयन्ते। धातु नाम किं? स्मरन्ति वा छात्राः? धातु नाम किं? क्रियापदस्य मूलरूपं धातुः इति वदति। क्रियापदस्य मूलरूपं। क्रियापदं नाम कर्ता यत् कार्यं करोति तत् कार्यं पदरूपेण वर्णयति। क्रियापदस्य मूलं धातुः भवति। प्रायः 2000 धातवः सन्ति। ते 10 गणेषु विभक्ताः सन्ति। एते पुनः परस्मैपदिनः, आत्मनेपदिनः, उभयपदिनः इति त्रिधा विभक्ताः। एतेषां क्रियापदानां 3 पुरुषाः भवन्ति। ते के? स्मरन्ति वा छात्राः? गतकक्ष्यां ज्ञातः न वा? प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। प्रथमपुरुषः इत्युक्ते किम् इति अहम् उक्तवती न वा? एतेषां पुनः 3 वचनानि भवन्ति। संस्कृते मात्र 3 वचनम् उक्तं न वा? एकवचनं, द्विवचनं, बहुवचनं। धातुभिः या क्रिया प्रतिपाद्यते तस्याः 3 कालाः भवन्ति। ते के? वदन्तु छात्राः। 3 कालाः: वर्तमानकालः, भविष्यत्कालः, भूतकालः। वर्तमानकालः पठति, बालकः पाठं पठति, सः शालां गच्छति। भविष्यत्कालः सः दोसां खादिष्यति, शालां गमिष्यति। भूतकालः सः पाठम् अपठत्, सः शालाम् अगच्छत्। एवमेव भवति। वर्तमानकाले धातोः लट् लकारः भवति। आज्ञा, प्रार्थना इत्यादिषु अर्थेषु धातोः लोट् लकारः भवति। भूतकाले लङ् लकारः भवति। वयं लट् रट् लकार क्रियापदानि जानन्ति। गतकक्ष्यां पठितं न वा छात्राः? अद्य लोट् लङ् लकाररूपाणि अधिगच्छामः। अस्तु वा छात्राः? अस्तु, पश्यतु। आज्ञाप्रार्थनादिषु लोट् लकारः भवति। आज्ञा: बालकः गृहं गच्छतु, गृहपाठं न कृतवान्, गच्छतु गृहम् इति वदन्ति वा? शिक्षकः न वदन्ति न वा? अत्र गच्छतु आज्ञार्थकः भवति, प्रार्थनार्थकः अपि भवति। गच्छतु, आगच्छतु इति वदामः न वा छात्राः? गृहं प्रति अतिथिजनाः आगच्छन्ति, तदा किं वदन्ति? आगच्छन्तु, आगच्छन्तु, उपविशन्तु इति वदन्ति न वा? तदा आगच्छतु, आगच्छन्तु बहुवचनरूपं। तदा प्रार्थना, यदा कोपः आगच्छति, गच्छतु, अत्र न तिष्ठतु इति वदामः, तदा आज्ञार्थकः भवति। आज्ञा, प्रार्थना, लोट् लकारः भवति। अत्र गच्छतु आज्ञार्थकः अपि भवति, प्रार्थनार्थकः अपि भवति। अत्र लोट् लकारस्य प्रयोगं कुर्वन्ति। लोट् लकारे आख्यातप्रत्ययः एवं भवति। पश्यतु, प्रथमपुरुषः एकवचनम् अतु, द्विवचनम् अतां, बहुवचनम् अन्तु। मध्यमपुरुषः किं भवति? अ, अतं, अत। उत्तमपुरुषः आनि, आव, आम। ज्ञातः न वा? प्रत्ययाः ज्ञातवन्तः न वा? एतद् इदानीं धातु प्रत्ययेन सह पट् धातु उपयुज्य वयं
रूपं पश्यामः। प्रथमपुरुषः पट् धातु उपयुज्यते चेत् अतु किं भवति पठतु, पट् अतां पठतां, पट् अन्तु पठन्तु। मध्यमपुरुषः पश्यामः पट् अ पठ, पट् अतं पठतं, पट् अत पठत, पट् आनि पठानि, पट् आव पठाव, पट् आम पठाम। ज्ञातः वा? मध्यमपुरुषः पट् अत पठत, पठत् न पठत। अग्रे गच्छामः। सर्वनामसः पट् धातोः रूपाणि पश्यामः वा छात्राः? पश्यतु, सर्वनाम वयं जानीमः। प्रथमपुरुष इत्युक्ते आङ्ग्लभाषायाः थर्ड् पर्सन्। सः, सा, बालकः, रामः, सीता, यत्किमपि भवति। अत्र पुल्लिङ्गं स्त्रीलिङ्गं स्वीकृतं। पश्यतु, सः पठतु अथवा सा पठतु। द्विवचनं किं भवति? भवन्तः जानन्ति, सः, तौ, ते, सा, ते, ताः, जानन्ति न वा छात्राः? तदेव, सः पठतु, तौ पठतां, ते पठन्तु, न चेत् सा पठतु, ते पठतां, ताः पठन्तु। मध्यमपुरुषः एकमेव, त्वं, त्वं पठ, युवां पठतं, यूयं पठत। उत्तमपुरुषः किं भवति? अहं पठामि, आवां पठाव, वयं पठाम, एवमेव भवति। अग्रे पश्यामः छात्राः। इदानीं गम् धातुः लोट्लकारं पश्यामः। गच्छतु, गच्छतां, गच्छन्तु, गच्छ, गच्छतं, गच्छत, गच्छानि, गच्छाव, गच्छाम। नाम गच्छतु बालकः गच्छतु, क्रीडतु बालकः पठतु, एवं गच्छतु प्रयोगः भवति। लोट्लकारः ज्ञातः न वा छात्राः? अग्रे पश्यामः। भूतकाले लङ्लकारः भवति। उक्तं नाम वर्तमानकाले लट्लकारः, आज्ञाप्रार्थना इत्यादिषु लोट्लकारः, भविष्यत्काले लृट्लकारः। भवन्तः जानन्ति, भविष्यति, भविष्यतः, भविष्यन्ति, तत्सर्वं। भूतकाले लङ्लकारः भवति। प्रथमपुरुषस्य वाक्यप्रयोगः कथं भवति पश्यामः। एकवचनं किं भवति? बालकः पाठम् अपठत्। पठति अस्ति नाम तत्र आरम्भे अकारः स्थापनीयं, पठति अर्धतः करणीयम्। एकवचने बालकः पाठम् अपठत्। द्विवचने किं भवति? बालकौ पाठम् अपठताम्। बहुवचने किं भवति? बालकाः पाठम् अपठन्। बालकः पाठम् अपठत्, ह्यः अपठत्, श्वः पठिष्यति, इदानीं पठति। बालकः पाठं पठति वर्तमानकाले, बालकः पाठं पठिष्यति भविष्यत्काले। बालकः पाठम् अपठत्, ह्यः अपठत्, परह्यः अपठत्, सोमवासरे अपठत्। ज्ञातः न वा? बालकः पाठम् अपठत्, बालकौ पाठम् अपठतां, बालकाः पाठम् अपठन्। मध्यमपुरुषस्य वाक्यप्रयोगः। एकवचनं पश्यतु, त्वं पाठम् अपठः। द्विवचनं युवां पाठम् अपठतं। बहुवचनं यूयं पाठम् अपठत। अपठः, अपठतम्, अपठत। उत्तमपुरुषस्य वाक्यप्रयोगः पश्यामः वा? एकवचनं किं भवति? अहं पाठम् अपठम्, अहं पाठम् अपठं, ह्यः अहं पाठम् अपठम्, सोमवासरे अहं पाठम् अपठम्, आवां पाठम् अपठाव। द्विवचनं। बहुवचनं किं भवति? वयं पाठम् अपठाम, वयं पाठम् अपठाम। पश्यतु, इदानीं हस् धातु। हस्, बालिका हसति न वा? लङ्लकार, परस्मैपदी धातुं पश्यामः वा? एकवारं वदामि, यथा कण्ठपाठः करणीयः तथैव वदामि। अहसत्, अहसताम्, अहसन्, अहसः, अहसतम्, अहसत, अहसम्, अहसाव, अहसाम। बालिका हसति इति, सा हसितवती। अहसत् भूतकालरूपम्। अहम् अहसम्, अहम् अहसम्। खेल् धातु, क्रीडति इति वदति न वा? बालकः कन्दुकेन क्रीडति न वा? खेलति, तस्य भूतकालरूपम् अखेलत्, अखेलताम्,
अखेलन् अखेलः अखेलतम् अखेलत अखेलम् अखेलाव अखेलाम। अग्रे गच्छामः। लट् लकार आत्मनेपदम् इदानीं पश्यामः। एतावत्पर्यन्तं परस्मैपदं दृष्टम्। आत्मनेपदं धातुषु परस्मैपदिनः आत्मनेपदिनः उभयपदिनः इति भवन्ति खलु छात्राः। परस्मैपदी धातुः आत्मनेपदरूपाणि अथवा आत्मनेपदी धातुः परस्मैपदरूपाणि न प्राप्नुवन्ति। परस्मैपदी एव भिन्नम्, आत्मनेपदी एव भिन्नं। पठति पठते न भवति, पठति पठते न भवति, तद् परस्मैपदी धातु एव। तद् वर्धते वर्धति न भवति, वर्धते एव। शोभते तद् आत्मनेपदी धातु एव भवति। अत्र पश्यतु, यथा उदाहरणं दत्तं पश्यतु। पठते पठेते पठन्ते अशुद्धं न भवति। तथैव सेवति सेवतः सेवन्ति न भवति, तत् सेवते सेवेते सेवते। आत्मनेपदी रूपम् आत्मनेपदी एव भवति, परस्मैपदी रूपं परस्मैपदी एव भवति। केचन धातवः उभयपदी अपि भवति। याचति अथवा याचते तादृशशब्दाः भवन्ति। पश्यामः आत्मनेपदी। लट् लकारः वृद् धातु आत्मनेपदं। वर्धते प्रथमपुरुष पश्यतु। द्विवचनं किं भवति? वर्धेते। बहुवचनं वर्धन्ते। मध्यमपुरुष वर्धसे वर्धेते वर्धद्वे वर्धे वर्धावहे वर्धामहे। इदानीं कथं वक्तव्यं तथैव पाठयामि। वर्धते वर्धेते वर्धन्ते वर्धसे वर्धेथे वर्धद्वे वर्धे वर्धावहे वर्धामहे। पश्यामः छात्राः। अन्यदेकः लट् लकारः शोभ धातु, इदपि आत्मनेपदं। कथं भवति? शोभते शोभेते शोभन्ते शोभसे शोभेते शोभद्वे शोभे शोभावहे शोभामहे। ज्ञातः न वा? शोभ धातु आत्मनेपदं कथं भवति इति ज्ञातम्। अग्रे पश्यामः। केचन विशेषक्रियारूपाणि भवति। एतत् अस् धातु लट् लकार परस्मैपदम् एव वदामि अहम्। एतत् अस्ति शब्दस्य अस्ति नास्ति स्मरन्ति न वा? वृष्टिः अस्ति वा छात्राः? मळे वृष्टिः अस्ति वा? कङ्कणम् अस्ति वा? कङ्कणं नास्ति, अस्ति। कङ्कणम् अस्ति, कङ्कणानि सन्ति, अस्ति सन्ति। ज्ञातः वा? अत्र तदेव विशेषरूपाणि। एतत् प्रथमपुरुष पश्यतु। अस्ति स्तः सन्ति। मध्यमपुरुष असि स्थः स्थ। उत्तमपुरुष अस्मि स्वः स्मः। अहं शालायाम् अस्मि, अहं गृहे अस्मि। वयं स्मः, वयं भारतदेशे स्मः। अहं भारतदेशे अस्मि, वयं भारतदेशे स्मः। घटी अस्ति, कङ्कणानि सन्ति। बहुवचनं। स्तः द्विवचनम्। एकवारं पाठयामि, वदामः। प्रथमपुरुष एकवचनं द्विवचनं बहुवचनं। प्रथमपुरुष मध्यमपुरुष उत्तमपुरुषः गन्तव्यं छात्राः। प्रथमपुरुषः कथम्? अस्ति स्तः सन्ति। मध्यमपुरुषः असि स्तः स्थ। उत्तमपुरुषः अस्मि स्वः स्मः। अग्रे पश्यामः। विशेषरूपाणि कृ धातु लट् लकार परस्मैपदी रूपं पश्यामः। करोति, सः कार्यं करोति, सः स्नानं करोति। करोति किं करोति? बालकः किं करोति? किं करोति बालकः? सः भोजनं करोति। करोति कार्यं करोति। एवं रूपं पश्यामः। किञ्चित् भिन्नम् अस्ति, कण्ठपाठमेव करणीयं छात्राः। प्रथमपुरुष पश्यतु। करोति कुरुतः कुर्वन्ति। बालकः कार्यं करोति, बालकौ कार्यं कुरुतः, बालकाः कार्यं कुर्वन्ति। बालकाः कुर्वन्ति, बालकः करोति। त्वं करोषि, युवां कुरुतः, यूयं कुरुथ, अहं करोमि, आवां कुर्वः, वयं कुर्मः।
अहं पाठं करोमि, वयं पाठं कुर्मः। अस्तु वा? एकवारं पाठयामि, वदन्तु। करोति, कुरुतः, कुर्वन्ति, करोषि, कुरुतः, कुरुथ, करोमि, कुर्वः, कुर्मः। ज्ञातः वा छात्र? अग्रे गच्छामः। अस्तु, पश्यतु छात्रः, अत्र छात्राः एका कथा अस्ति, पश्यामः वा? अत्र रक्तवर्णे यद् लिखितमस्ति इदानीं कृतः पाठस्य एव, तद् किञ्चित् पश्यन्तु। पुरा कश्चन महर्षिः शकटमार्गे धावन्तं कश्चित् कीटम् अपश्यत्। सः मुनिः सर्वज्ञः आसीत्, अतः सः सर्वप्राणिनाम् इह परगतिं भाषाञ्च अजानत्। सः कीटम् अपृच्छत्, रे कीट, कुत्र धावसि? ज्ञातः वा? पुरा कश्चन महर्षि शकटमार्गे, शकट इत्युक्ते ಬಂಡಿಗಳೆಲ್ಲ ಹೋಗ್ತಾವಲ್ಲ ಆ ಥರದ ಮಾರ್ಗ, ತತ್ರ ಏಕ ಕೀಟ ಧಾವತಿ ನಮ, ತತ್ರ शकटमार्गे ಧಾವಂತಂ ಕಶ್ಚಿತ್ ಕೀಟಂ, ಯಾವುದೋ ಒಂದು ಕೀಟ, ಕಶ್ಚಿತ್ ಅಂದರೆ ಯಾವುದೋ ಒಂದು, ಧಾವಂತಂ ಓಡ್ತಾ ಇರ್ತಕ್ಕಂಥ, ಕಶ್ಚಿತ್ ಕೀಟಂ ಅಪಶ್ಯತ್, ಪಶ್ಯತು ಲಂಗ್ ಲಕಾರ, ಕಥಂ ಉಪಯೋಗ ನಮ, ಅಪಶ್ಯತ್ ನೋಡಿದನು. ಸಹ ಮುನಿಃ ಸರ್ವಜ್ಞಃ ಆಸೀತ್, ಸಹ ಮುನಿ ಸರ್ವಂ ಜಾನಾತಿ ಸ್ಮ, ಆಸೀತ್ अस्ति आसीत्, अतः सः सर्वप्राणिनां इह परगतिं भाषां च अजानत्, जानाति अजानत्, सर्वप्राणिनां इह पर, ಹಿಂದಿನದು ಈಗಿನದು ಮುಂದಿನದು ಸರ್ವಂ ಗತಿಮಪಿ ಜಾನಾತಿ ಭಾಷಾಂ ಚ ಅಜಾನತ್, ತದ್ ಲಂಗ್ ಲಕಾರ. ಸ ಕೀಟಂ ಅಪೃಚ್ಛತ್, ಸ ಕೀಟಂ ಅಪೃಚ್ಛತ್ ಕೇಳಿದನು, ರೇ ಕೀಟ ಕುತ್ರ ಧಾವಸಿ, ಎಲ್ಲಿಗೆ ಓಡ್ತಾ ಇದ್ಯಾ ಇತಿ. ಕುತತೆ ಭಯಂ ಆಗತಂ, ಯಾಕೆ ನಿಮಗೆ ಇಷ್ಟೊಂದು ಭಯ, ಯಾಕೆ ಓಡ್ತಾ ಇದ್ದಿ ಇತಿ. ಕೀಟಃ ಅಕಥಯತ್, ಪಶ್ಯತು ಲಂಗ್ ಲಕಾರ, ಭೋಃ ತಪೋಧನಃ ತತ್ರ ಪಶ್ಯತು, ತತ್ರ ಪಶ್ಯತು, शकटः वेगेन आगच्छति, ಅಲ್ಲಿ ಬಂಡಿ शकट वेगेन आगच्छति, एतस्य शब्दं श्रुत्वा मम तु महत् भयम्, अतः जीवरक्षणार्थं शीघ्रं धावामि. शकटस्य ಶಬ್ದಂ ಶ್ರುತ್ವ, ಆ ಶಕಟ ಅದು ಕೆಳಗೆ ಎಲ್ಲೋ ಹೋಗ್ಬಿಡ್ತೇನೆ, ನಾನು ಸತ್ತೋಗ್ತೇನೆ ಅಂತ ನನಗೆ ಭಯ, ಆ ಶಬ್ದ ಕೇಳಿದರೆ ಭಯ. ಅತಹಂ ಜೀವರಕ್ಷಣಾರ್ಥಂ, ನನ್ನ ಜೀವದ ರಕ್ಷಣೆಗೋಸ್ಕರ ಶೀಘ್ರಂ ಧಾವಾಮಿ ಇತಿ ಕೀಟಃ ವದತಿ. ತದಾ ಮುನಿಃ ಅವದತ್, ಜೀವರಕ್ಷಣಮೇವ ಅಂತಿಮಲಕ್ಷ್ಯಂ ಕಿಂ, ಜನ್ಮಾಂತರಂ ಲಬ್ಧ್ವಾ ಇತೋಪಿ ಸಾಧನಾಂ ಕರ್ತುಂ ಶಕ್ಯತೆ ಕಿಲ. ಏತತ್ ಶ್ರುತ್ವಾ ಕೀಟ ಅಗದತ್, ಹೇ ಮಹಾಮುನೆ, पूर्वस्मिन् जन्मनि धनाढ्योऽहं कृपणः दुर्बुद्धि च आसम्. तदा मुनि अवदत् लंಗ್ ಲಕಾರ, ಜೀವರಕ್ಷಣಮೇವ ಅಂತಿಮ ಲಕ್ಷ್ಯಂ ಕಿಂ, ಜೀವನ ರಕ್ಷಣೆ ಮಾಡೋದೇ ನಿನ್ನ ಜೀವನದಲ್ಲಿ ಅಂತಿಮ ಲಕ್ಷ್ಯವಾ, ನಿನ್ನ ಗುರಿ ಅಷ್ಟೇನಾ. ಜನ್ಮಾಂತರಂ ಲಬ್ಧು ಇತೋಪಿ ಸಾಧನಂ ಕರ್ತುಂ ಶಕ್ಯತೆ, ಇನ್ನೊಂದು ಜನ್ಮ ಪಡೆದು ನೀನು ಇನ್ನೂ ಸಾಧನೆ ಮಾಡ್ಬೋದಲ್ವಾ, ಸಾಧನಂ ಕರ್ತುಂ ಶಕ್ಯತೆ ಕಿಲ್ಲ. ಏತತ್ ಶ್ರುತ್ವಾ ಕೀಟ ಅಗದತ್, ಇದನ್ನು ಕೇಳಿ ಕೀಟ ಹೇಳ್ತಂತೆ, ಹೇ ಮಹಾಮುನಿ, ಪೂರ್ವಸ್ಮಿನ್ ಜನ್ಮನಿ ಅಹಂ ಧನಾಢ್ಯೋಹಂ, ತುಂಬ ಧನವಂತ, ಧನಾಢ್ಯ ಇತ್ಯುಕ್ತೆ ಧನವಂತಹ, ಕೃಪಣಃ ದುರ್ಬುದ್ಧಿ ಚ ಆಸಂ, ನನ್ನ ಹತ್ರ ಹಣ ಇತ್ತು, ಕೃಪಣಃ ಜಿಪುಣನಾಗಿದ್ದೆ, ಯಾರಿಗೇನು ಕೊಡ್ತಾ ಇರಲಿಲ್ಲ, ದುರ್ಬುದ್ಧಿ ಚ ಆಸಂ ಕೆಟ್ಟ ಬುದ್ಧಿನೂ ಕೂಡ, ಆಸಂ ಪಶ್ಯತು ಅತ್ರ ಆಸಂ ಲಂಗ್ ಲಕಾರಸ್ಯ ರೂಪಂ ಪಶ್ಯಾಮಃ. ಪರಂತು ವೃದ್ಧಾಯಾಃ ಮಾತು ಸೇವಾಂ ಅಕರವಂ, ಪರಂತು ಅಹಂ ಕಿಂ ಕೃತವಾನ್, ಮಾತಾ ವೃದ್ಧಾ ಅಸ್ತಿ ತಸ್ಯ ಸೇವಾಂ ಅಕರವಂ, ಅಸ್ಯಾಹ ಸೇವಾಯಾಹ ಮಹಿಮ್ನಾ ಅಹಂ ಪೂರ್ವವೃತ್ತಂ ಸ್ಮರಾಮಿ. ಆ ತಾಯಿಯ ಸೇವೆ ಮಾಡೋದ್ರಿಂದ ನನಗೆ ಹಿಂದಿನ ಜನ್ಮದ ಎಲ್ಲ ಘಟನೆಗಳು ಗೊತ್ತಿದೆ, ನಾನು ಏನಾಗಿದ್ದೆ ಹಿಂದೆ ಅದೆಲ್ಲ ನನಗೆ ನೆನಪಿದೆ, ನಮಗೆಲ್ಲ ನೆನಪಿಲ್ಲ. ವಯಂ ನ ಸ್ಮರಾಮಃ ನ ಛಾತ್ರ, ಪೂರ್ವಜನ್ಮನಿ ಕಿಂ ಆಸಂ ತತ್ಸರ್ವಂ ವಯಂ ನ ಜಾನೀಮಃ, ಪರಂತು ಕೀಟಃ ಸ್ಮರತಿ ಕಿಮರ್ಥಂ, ಮಾತುಃ ಸೇವಾಃ ಮಹಿಮ್ನ ತದು. अतः वदति न अस्माकं संस्कृति मध्ये मातृदेवो भव पितृदेवो भव, न वा, मातुः सेवा करणीयः छात्राः. अतः एषः कीटः पूर्वस्मिन् जन्मनि धनाढ्यः आसीत्, ಧನವಂತಃ ಆಸೀತ್, ತುಂಬ ರಿಚ್ ಪರ್ಸನ್ ಆಗಿದ್ದ, ತಾಯಿಯ ಸೇವೆ ಮಾಡೋದ್ರಿಂದ ಅವನಿಗೆ ಹಿಂದಿನ ಜನ್ಮದೆಲ್ಲ ನೆನಪಿದೆ. ಅಸ್ಯ ಸೇವಾಯಾಹ ಮಹಿಮ್ನ ಅಹಂ ಪೂರ್ವತನಂ ಸ್ಮರಾಮಿ. ಹೇ ಮಹಾಪ್ರಾಜ್ಞಾ ಮಾಂ ರಕ್ಷ, ಪಶ್ಯತು ಲೋಟ್ ಲಕಾರ,
त्वं मां रक्ष नन्ननु रक्षिसु भवतः करुणामयि भवतु इति दुःखेन प्रार्थयत् भवतः करुणा निन्न करुणे मयि भवतु ನನ್ನ ಮೇಲೆ ಇರಲಿ ಭವತು ಭವತಾಂ ಭವಂತು ಲೋಟ್ಲಕಾರ ಇತಿ ದುಃಖೇನ ಪ್ರಾರ್ಥಯ ದುಃಖದಿಂದ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತು ತದಾ ಸಹ ಮುನಿಃ ಅಹಂ ತ್ವಾಂ ಕೀಟಜನ್ಮನಃ ತಾರಯಿಷ್ಯಾಮಿ ನಾನು ನಿನ್ನನ್ನು ಕೀಟಜನ್ಮದಿಂದ ಮೇಲೆತ್ತುತ್ತೇನೆ ಇತಿ ಉಕ್ತ್ವಾ ಬಲಾತ್ ತಂ ಕೀಟಂ ಅತಾರಯತ್ ಆ ಕೀಟದ ಜನ್ಮವನ್ನು ಉದ್ಧಾರ ಮಾಡಿದನು ज्ञातवा कथा अर्थः अभवत् न वा छात्राः तद्रूपं सर्वं जानन्ति भवन्तः अतः कथा सम्यक् अर्थः अभवत् सम्यक् अर्थः अभवत् अस्तु अग्रे पश्यामः अभ्यासं पुनर्मननं कुर्मः पुनर्मननं यद् पठितम् एकवारं मननं कुर्मः इतरवचनद्वयं लिखता छात्रः अत्र पठतः हसामि गच्छन्ति अनमताम् अस्ति तत्र इतर एकवचनं द्विवचनं बहुवचनम् अत्र द्विवचनमस्ति एकवचनं बहुवचनं लेखनीयं लिखामः वा पठसि पठतः पठथ हसामि हसावः हसामः उत्तमपुरुषः स्मरन्ति न वा पश्यतु गच्छन्ति इति अस्ति प्रथमपुरुषस्य गच्छति गच्छतः गच्छन्ति पश्यतु लङ् लकार अनमत् द्विवचनमस्ति अनमताम् अनमन् ज्ञातः वा अग्रे पश्यामः इतरवचनद्वयं पुनः हससि हसथः हसथ पठिष्यति पठिष्यतः पठिष्यन्ति बहुवचनरूपम् अत्र शोभेते अस्ति शोभते शोभेते शोभन्ते गच्छानि लोट् लकार गच्छाव गच्छामः पश्यतु क्रियाकलाप पश्यामः उदाहरणानुसारं भूतकालवाक्यानि लिखता उदाहरणं दत्तमस्ति वर्तमानकाले अस्ति भूतकालं भवन्तः परिवर्तनं करणीयं सः पठति सः अपठत् पठति अयोजनीयम् अर्धतः कृतं नाम रामः वनं गच्छति किं भवति रामः वनम् अगच्छत् रमालेखन्या लिखति रमालेखन्या अलिखत् बालकः उत्तरं यच्छति बालकः उत्तरम् अयच्छत् वृक्षात् फलं पतति वृक्षात् फलम् अपतत् ज्ञातः न वा अग्रे पश्यामः उचितक्रियापदेन रिक्तस्थानं पूरयत अत्र उत्तरत्रयं दत्तमस्ति बालकाः पुस्तकम् अपठम् अपठत् अपठन् अस्ति उत्तरं किं बालकाः पुस्तकम् अपठन् अत्र बालकाः बहुवचनम् अस्ति बालकः चेत् अपठत् भवति स्म अहम् अपठम् अत्र बालकाः पुस्तकम् अपठन् सिंहः वने गर्जति न वा गगने मेघाः मेघाः मेघः न गगने आकाशे मेघाः किं भवति चलन्ति बहुवचनं चलन्ति न वा छात्र अहम् अहं पूजा अकरवम् अहं सः अकरोत् अहं त्वं गृहं गच्छ मध्यमपुरुष यदा त्वम् आगच्छति गच्छ अग्रे पश्यामः संयोजयत छात्राः अहं त्वं गौरी माधवः वयं यूयम् इति अस्ति अत्र गायति गच्छाम पठ लिखत अपिबं खादति इति अस्ति उत्तराणि पश्यामः पश्यतु अत्र अन्वेषणं करोतु अहं यदा आगच्छति किं भवितव्यम् अहम् अपिबं यदा अहम् आगच्छति अपिबं त्वं यदा आगच्छति किं भवितव्यं छात्राः पठ लोट्लकारस्य पठतु पठतां पठन्तु पठ त्वं पठ गौरी किं करोति गौरी गायति गौरी प्रथमपुरुष गायति माधवः किं करोति खादति माधवः प्रथमपुरुष खादति वयं वयं किं भवति गच्छाम वयं गच्छामः लोट् लकार लट् लकार चेत् गच्छामः भवति स्म वयं गच्छाम ज्ञातः वा यूयं यूयं किं भवति लिखत त्वं युवां यूयं लिखसि लिखतः लिखथ यूयं लिखत ज्ञातः वा छात्राः प्रतिदिनम् अभ्यासं कुर्वन्तु एवमेव तदा सम्यक् ज्ञातुं शक्यते छात्राः अस्तु छात्राः
इदानीं गृहकार्यं पश्यामः वा? गृहकार्यं कुर्वन्ति न वा? पश्यतु, तत्र गृहकार्यं दत्तमस्ति, भवन्तः कुत्र दृष्ट्वा लिखन्ति? एते पाठाः सर्वं यूट्यूब् मध्ये मिलति न वा छात्राः? पुनः पुनः पश्यन्तु, पुनः पुनः अवलोकयन्तु, तदा एतस्य उत्तरं लेखितुं सुलभः भवति। प्रयत्नं कुर्वन्ति न वा छात्राः? पश्यतु, पुरुषत्रयेषु लिखता, पठति। पुरुषत्रये इत्युक्ते भवन्तः जानन्ति, पुरुषत्रयः पुरुषाः सन्ति, प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। इदानीं पठति शब्दं पुरुषत्रयेषु लेखनीयं, न तवा एकवचन, द्विवचन, बहुवचन, सर्वेषु पुरुषेषु वचनेषु लेखनीयं। पठति, कः लकारः स्मरन्तु, खादिष्यति, वसतु। द्वितीय लकारपुरुषवचनानि लिखता। इदानीं भवन्तः लट् लकार, लङ् लकार, लोट् लकार सर्वं जानन्ति। अनन्तरं परस्मैपदी अपि जानन्ति, आत्मनेपदी लट् लकारमपि जानन्ति। इदानीम् अपिबत्, कः लकारः, कः पुरुषः, कः वचनः? चिन्तयतु छात्राः। हसिष्यति, हसिष्यति कः लकारः? वदानि, वदानि, वदाव, वदम। स्मरन्तु छात्राः, न स्मरन्ति चेत् पुनः यूट्यूब् पश्यन्तु, तदा ज्ञातुं शक्नुवन्ति। पुनः लेखितुं प्रयत्नं कुर्वन्तु। अग्रे पश्यामः, इतरवचनरूपाणि लिखता। वचनं त्रयम्, एकवचनं, द्विवचनं, बहुवचनम् इति वचनत्रयम्। अत्र अपठत्, अपठत् एकवचने अस्ति न वा छात्राः? अन्यद् वचनं लिखतु। एकवचनमस्ति, द्विवचनं, बहुवचनं लिखतु। तथैव केलिष्यामि, उत्तमपुरुषे अस्ति, एकवचनमस्ति न वा? केलिष्यामि। सेवसे, सेवते, सेवेते, सेवन्ते, सेवसे। स्मरन्तु, इतरवचनरूपाणि लिखन्तु। इदानीं छात्राः भूतकाले परिवर्तयत। भूतकाल इत्युक्ते लङ् लकारः, स्मरन्ति न वा? इदानीं बालः जलं पिबति, बालः जलं पिबति। वर्तमानकाले लट् लकारे अस्ति, बालः जलं पिबति, लट् लकारे अस्ति। भूतकालः लङ् लकार करणीयं। किं स्थापनीयं? स्मरन्ति न वा? अहम् उक्तवती, अस्थापनीयम्, अर्धत करणीयं न वा? तथैव बालः जलं पिबति। चिन्तयतु कथं करणीयमिति, विचिन्त्य लिखन्तु छात्राः। ताः चित्रं पश्यन्ति, सा ते ताः, बहुवचनं। पश्यति, पश्यतः, पश्यन्ति, बहुवचनं। एतद् लङ् लकार करणीयं, लङ् लकार बहुवचनं करणीयं। विचिन्त्य लिखतु छात्राः। त्वं शालां गच्छसि, त्वं मध्यमपुरुषे अस्ति, भूतकाल लङ् लकारं कुर्वन्तु। अहं सायं खेलामि, अहम्, अहं सायं खेलामि, ज्ञातः वा? अहम् इति अस्ति, खेलामि इति अस्ति, तद् अहं सायं लङ् लकारः करणीयः छात्र। अस्तु वा? अस्तु छात्राः, अभ्यासं कुर्वन्तु, सम्यक् पठन्तु, पुनः पुनः यूट्यूब् दृष्ट्वा अभ्यासं कुर्वन्तु। पुस्तकमपि अस्ति भवतः समीपे, पुस्तकं दृष्ट्वा एतत् सर्वं गृहपाठं लिखतु। यदा शाला भवति न वा, ओपन् भवति, तदा दर्शयन्तु छात्राः, अभ्यासं कुर्वन्तु। एकश्लोकं वदामि। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। शुभं भूयात्। जयतु संस्कृतं, जयतु भारतम्।